रामचरितम् एवं च महावीरचरितम्। प्रथम तावत् मालती माधवम् यत् प्रकरणम् अस्ति एवं च उत्तर रामचरितम् महावीरचरितम् नाटकद्वयम्। उत्तर रामचरिते सप्तांकाः सन्ति, रस करुणः, रीति वैदर्भी, वृत्ति अभिधानम् अभिधा वृत्तिः। उत्तर रामचरितस्य उपजीव्यम् तावत् वाल्मीकि रामायणस्य उत्तरकाण्ड। उत्तर रामचरिते श्लोक संख्या तावत् 256 एवं च नमस्कारात्मक मंगलाचरण अत्र कृतम् अस्ति। अत्र रामचन्द्रस्य राज्याभिषेकात् प्रारभ्य सीतायाः पाताले अन्तर्धानं तावत्पर्यन्तम् इति वृत्तं वर्णितम् अस्ति। तर्हि इदानीं तु महोदय एव सर्वं कथयिष्यन्ति, तर्हि वयं श्रुणुमः। महोदय, हलो हलो महोदय, श्रूयते श्रूयते श्रूयते। तर्हि महोदय स्टार्ट् कुर्वन्तु भवन्तः। प्रिय छात्रः, ओडिशा राज्य मुक्त विश्वविद्यालय पाठ्यक्रमे भवतां स्वागतम्। अद्य एतस्य पाठ्यक्रमस्य संचालन सन्दर्भे ओडिशा राज्य मुक्त विश्वविद्यालयस्य प्रियतम कुलपतिनां, कुलसचिवानां, अन्येषां पदाधिकारिणां तथा च अस्य कार्यक्रमस्य समन्वयकानां प्रताप मेयर महोदयानां सर्वेषां कृते कृतज्ञताः विनिवेद्यन्ते। अत्यन्तं सरलया संस्कृतभाषया उत्तरामचरितस्य पाठ्यक्रमः अस्माभिः प्रस्तुतः अस्ति। तत्र ब्लॉक 3 ड्रामा इति सन्दर्भे प्रथमखण्डे अत्र यूनिट् चतुष्टयं परिकल्पितमस्ति। तत्रापि आदौ वयं किञ्चित् श्रोतुम् इच्छामः। अस्मिन् पाठ्यांशे तृतीयखण्डे चतुर्थखण्डे महाकविप्रणीतं महाकविभवभूतिप्रणीतं वाल्यूम् टेते हेलो, हाँ से तांको बंद कर दी चंदी तांको कौन तो तांको जंदी बंद करी महोदय। भवतां तत्र म्यूट् अस्ति महोदय। सर तरी आरम्भ तो मम वाक्यानि न श्रुतानि न श्रुतानि सर, इदानीमेव श्रूयते सर। तत्र मध्ये काचित् समस्या आसीत् एतदर्थं महोदय पुनः एकवारं कृपया महोदय वन् मिनिट् महोदय। एका सूचना अस्ति, यदि ये क्वश्चन् कर्तुम् इच्छन्ति तर्हि फर् युर् कैण्ड् इन्फर्मेशन् यदि क्वश्चन् कर्तुम् इच्छन्ति चेत् प्रश्नान् कर्तुम् इच्छन्ति चेत् for your kind information we have a discussion session at the last moment, means before 15 minutes you can ask the questions to sir and sir will give the answer of that sir. panchadasha nimishebhya purvam eva vayam tatra prashna prashnasya swikaranam kurma evam cha bhavanta eva tatra answer yachanti. samichana samichana tari kathayan tari jabi mama vakyani naiva srutani
तरी पुनरेकवारं अहं कथयितुम् इच्छामि महोदय छात्रः ओडिशा राज्य मुक्त विश्वविद्यालय पाठ्यक्रमे भवतां स्वागतम् अस्य पाठ्यक्रमस्य संचालन सन्दर्भे प्रथम ओडिशा राज्य मुक्त विश्वविद्यालयस्य प्रियतम कुलपतिनां कुलसचिवानां सर्वेषां पदाधिकारिणां विशेषतः अस्य कार्यक्रमस्य समन्वयकानां कृते मया कृतज्ञताः विनिवेद्यन्ते अस्मिन् पाठ्यांशे तृतीयखण्डे चतुर्थखण्डे च महाकवि भवभूतिप्रणीतम् उत्तररामचरितम् इति प्रसिद्धं नाटकं पठितुं कश्चिद् अवसरः परिकल्पितः तृतीयखण्डस्य चत्वारः पाठाः भवन्ति तत्र प्रथमे पाठे महाकवेः भवभूतेः परिचयः शैली तथा उत्तररामचरितस्य प्रथमाङ्कस्य संक्षिप्तकथावस्तुविषये चर्चा कृतास्ति इतः पूर्वं भवन्तः जानन्ति यत् काव्येषु नाटकं रम्यम् इति तत्र महाकवेः कालिदासाद अनन्तरं संस्कृतनाट्यकारेषु भवभूतेः महती प्रसिद्धिरस्ति संस्कृतसाहित्ये काव्यं दृश्यसर्वत्ववेदना द्विविधं भवति नाटकं दृश्यकाव्यत्वेन गृह्यते संस्कृतनाटकेषु महाकविभवभूतेः स्थानं स्वतन्त्रं भवति तस्य कवित्वं पाण्डित्यं च अनेन नाटकेन जगति विख्यातं भवति अतः कथ्यते उत्तरे रामचरिते भवभूतिर्विशिष्यते इत्यादि अस्मिन् नाटके सप्त अङ्काः सन्ति मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामचन्द्रस्य लोकोत्तरं चरित्रम् अत्र वर्णितमस्ति अस्य नाटकस्य पठनेन रामादिवत् वर्धितव्यम् इत्यादि काव्योपदेशः सहजतया अस्माभिः प्राप्तुं शक्यते अतः सरलसंस्कृतभाषया अस्य नाटकस्य पठनाय ओडिशाराज्य मुक्त विश्वविद्यालयपक्षतः अत्र कश्चित् प्रयासः विधीयते इति ते सर्वेपि पदाधिकारिणः अस्माभिः पुनः पुनः धन्यवादवचनैः सम्वर्ध्यन्ते आदौ वयं महाकवेः भवभूतेः विषये किञ्चित् विचारयामः विदर्भदेशस्य पद्मपुरनिवासी महाकविः भवभूतिः काश्यपगोत्रीयः कृष्णयजुर्वेदस्य तैत्तिरीयशाखान्तर्गतः पञ्चाग्निपूजकः ब्राह्मणः आसीदिति समीक्षकाः विचारयन्ति यतः अस्य पूर्वजाः सदाचारसम्पन्नः वेदाध्ययनतत्पराश्च आसन् ते पूर्वजाः काव्यकलाकुशलाः अभवन् तेषु कश्चन महाकविरभवत् इति अनुमीयते तस्मिन् पवित्रकूले भवभूतेः जन्म अभवत् अस्य पितामहः भट्टगोपालः पिता नीलकण्ठः माता जतुकर्णी कुत्रचित् जातुकर्णी इत्यपि उल्लेखः इति ज्ञायते अस्य श्रीकण्ठः इत्यपि अपरं नाम श्रीयते अस्य आविर्भावकालः अशीत्युत्तरषट्शतम् ईसवीयतमवर्षात् पञ्चाशत् उत्तर सप्तशत ईसवीयतमवर्षाभ्यन्तरे आसीदिति समीक्षकाणां निश्चयः अस्य नाटकेषु प्रयुक्तेन पदवाक्यप्रमाणज्ञः इति अनेन पदेन अयं व्याकरणे मीमांसायां न्यायशास्त्रे च अतीव विद्वान् इति स्पष्टं ज्ञायते महाकवि भवभूतिना त्रीणि रूपकाणि रचितानि सन्ति तानि यथा भवन्तः जानन्ति मालती माधवं महावीरचरितम् उत्तररामचरितं चेति आदौ अत्र प्रसङ्गवशात् वयम् उत्तररामचरितमिति नाटकस्य शैलीविषये किञ्चित् आलोचयामः महाकवेः भवभूतेः शैली सहृदय हृदयकारिणी वर्तते अतः अस्य महाकवेः प्रतिभया
प्रभाविताः अनन्तरवर्तिनः पण्डितः अस्य कीर्तिं बहुधा कीर्तयन्ति। तत्र कविराज राजशेखरः स्वात्मानं साक्ष्या वाल्मीकेस्तथा भवभूतेश्च अवतार रूपेण मनुते बभूव वाल्मीक भव कविपुरा ततः प्रपेदे भूमिभर्तृमेच्छताम् इतः पुनर्यो भवपूर्तिरेखया सवर्तते सम्प्रति राजशेखरः। क्षेमेन्द्र कवि ही स्वीय स्मृततिलक ग्रंथे भवभूतेः पद्य रचना शैलीं प्रशंसन लिखति। भवभूते शिखरिणी निरर्गल तरंगिणी चकिता घन संदर्भे या मयूरी वनृत्यति। भवभूतिना स्वीय रूप केशु शिखरिणी वृत्तेन सुललितानि पद्यानि विरचितानि। अतः तस्य शिखरिणी नदीव अप्रतिहत धारया प्रवहति दृष्टि समये चकिता मयूरीव च नृत्यति। पद्मपुराणस्य पातालखण्डे विद्यमानस्य रामायणस्य उत्तराकाण्डम् आधारीकृत्य भवभूतिना इदं नाटकं विरचितमस्ति इति ज्ञायते। अनेन रचितेषु त्रिषु रूपकेषु एतदेव श्रेष्ठतमं प्रतिभाति। कवित्वदृष्ट्या नाट्यकौशलदृष्ट्या च नाटकमिदम् अत्यन्तम् उत्कृष्टमस्ति। अस्मिन् नाटके जगज्जनन्या सीतायाः पुनः निर्वासनवृत्तान्तः प्राधान्येन वर्णितोऽस्ति। कवि सीतापरित्यागे श्रीरामस्य दोषः कोऽपि नास्ति इति सत्यं तथ्यं स्पष्टं प्रकटयति। केवलं लोकस्य परिरक्षणार्थं श्रीरामेण सत्य दयादिधर्मः आचरितः। सीतावियोगे अपि तस्याः सद्गुणान् मधुरवचनानि च स्मरन् श्रीरामचन्द्रः अतीव दुःखपीडितो भवति। तस्मिन् नाटके करुणरसः प्रधानः सन् श्रीरामस्य दुःखेन सह सहृदय हृदयमपि आन्दोलयति। तत्र स्नेहं दयां च सौख्यं च यदि वा जानकीमपि आराधनाय लोकस्य कुञ्चतो नास्ति मे व्यथा। केषुचित् पुस्तकेषु आराधनाय लोकानां कुञ्चतो नास्ति मे व्यथा इति पाठभेदोऽपि दृश्यते इति श्रीरामचन्द्रस्य अतिकठोरप्रतिज्ञा नाटके करुणरसं परिपोषयति। अत्र नाटकस्य विषये यदा वयम् आलोचयितुम् इच्छामः आदौ अत्र प्रथमाङ्गस्य संक्षिप्तं कथावस्तु कथमस्ति इति किञ्चित् अहं सूचयितुम् इच्छामि। कविः नाटकस्य प्रारम्भे शिष्टपरम्परानुरोधेन मङ्गलपद्यं निबध्नाति। इदं मङ्गलाचरणरूपं नमो वचनं पुरातनकविभ्यः व्यास वाल्मीकि कालिदासादिभ्यः समर्पयति तथा परमात्मनः अंशभूतां वाग्देवतां च वन्दते। नाटके मङ्गलपद्यमिदं नान्दी इति नाम्ना ज्ञायते। नान्दी अनन्तरं सूत्रधारः नाट्याभिनयं प्रस्तौति। तत्र उत्तरामचरितस्य नान्दीपद्यं भवन्तः अवश्यं पुस्तके पठन्तु। इदं कविभ्यः पूर्वेभ्यो नमो वाकं प्रशास्महे वन्दे महीचतां वाचम् अमृताम् आत्मनः कलामि। एवं नान्दी अनन्तरं सूत्रधारः नाट्याभिनयं प्रस्तुत। प्रथमाङ्कस्य नाम चित्रदर्शनमिति कविना तत्र नामकरणं प्रदत्तं। चित्रदर्शनेन सीतायाः वनभ्रमणेच्छायाः वर्णनेन सीतानिर्वासनम् इति प्रथमाङ्कस्य मुख्यं प्रतिपाद्यं कथावस्तु सिध्यति। लङ्काधिपतेः रावणस्य संहारानन्तरं भगवतः श्रीरामचन्द्रस्य राज्याभिषेकमहोत्सवः
परिपालितः इति सूत्रधारवचनात् ज्ञायते। ततः महोत्सवानन्तरं सर्वेपि युद्धे सहायकाः सम्मानपूर्वकं निजभवनानि प्रति श्रीरामचन्द्रेण प्रेषितः इति नटवचनाद् अवगम्यते। तत्र द्वादशवार्षिकयज्ञनिमित्तं रामस्य मातः अपि कठोरगर्भां जानकीं ध्याय ऋष्यशृङ्गस्य आश्रमं प्रति प्रस्थितः। कवि प्रस्तावनामुखेन इदमपि सूचयति यत् दुर्जनः जनः स्त्रीणां चरित्रे तथा वाण्यामपि दोषं पश्यति। अतः लङ्कानगर्यां स्थितायाः अग्निशुद्धौ अपि चरित्रं दुर्जनः दूषयति। ततः आत्मीयजनानां प्रस्थानेन दुःखितायाः जानक्यः परिसान्त्वनाय श्रीरामः वासगृहं प्रविशति इति तत्र नाटके सूच्यते। तदा श्रीरामसीतयोः सम्भाषणावसरे अष्टावक्त्रः प्रविशति, स च कुलगुरोः वसिष्ठस्य सन्देशं ददाति। एवं च सीतायाः गर्भदोहदः सम्पादयितव्यः इति भगवत्याः अरुन्धत्याः कौसल्यादीनां च सन्देशं श्रावयति। श्रीरामचन्द्रः प्रजानुरञ्जनाय सकलमपि सौख्यं परित्यक्तुं गुरोः वचनात् कृतसङ्कल्पः। ततः लक्ष्मणः चित्रकारेण रचितां सीतायाः अग्निशुद्धिपर्यन्तं चित्रवीथिकां श्रीरामाय प्रदर्शयति। सीता तत्र विद्यमानानि चित्राणि विलोक्य पुनरपि वनगमनम् अभिलषति। कवि स्वीय रचनाकौशलेन चित्रदर्शनद्वारा सीतायाः वनभ्रमणेच्छां प्रतिपादयति। अनेन सीतानिर्वासनाय मार्गः प्रशस्तः भवति। कवेः नाट्यकलायाः चातुर्यमपि चित्रदर्शनेन प्रमाणितं भवति। सीतानिर्वासनार्थं श्रीरामचन्द्रः कृतनिश्चयः, किन्तु सीता विषयेऽस्मिन् नैव जानाति। केवलं सा स्वीयां वनभ्रमणेच्छां प्रकटयति। अतः कवि श्रीरामस्य चारुचरित्रं कलङ्करहितं कर्तुं सर्वथा प्रयत्नवान् इति परिलक्ष्यते। ततः श्रीरामस्य आज्ञया जानक्यः वनभ्रमणेच्छा व्याजेन निर्वासनाय लक्ष्मणेन रथः सज्जीकृतः। सीता रघुकुलदेवताभ्यः प्रणामान् निवेदयन्ति रथारूढा जाता। ततः रङ्गमञ्चात् सर्वे निष्क्रान्तः इति चित्रदर्शनं नाम प्रथमोऽङ्कः समाप्तः। अस्मिन् अङ्के विविधछन्दोभिः 51 पद्यानि विलसन्ति। तेषु केषाञ्चन पद्यानां व्याख्यानानि अस्माभिः अत्र आलोचयितुं शक्यन्ते। समयसङ्कोचदृष्ट्या उदाहरणरूपेण कानिचित् पद्यानि अत्र आलोचयामः। अन्यानि पद्यानि भवन्तः सहायकग्रन्थेभ्यः पठितुं शक्नुवन्ति। आदौ उत्तररामचरिते यद् मङ्गलपद्यं मया श्रावितं पुनरेकवारं शृण्वन्तु। इदं कविभ्यः पूर्वेभ्यो नमोवाकं प्रशास्मै, वन्दे मही च तां वाचम् अमृताम् आत्मनः कलाम् इति। कस्यचित् पद्यस्य यदा वयं तत्र अध्ययनं कर्तुं गच्छामः तत्र एकं सूत्रं भवति। प्रथमतः सन्धिविच्छेदं कुर्वन्तु, प्रतिपदं परिशीलयन्तु, पदच्छेदं कुर्वन्तु। यथा इदं कविभ्यः पूर्वेभ्यः नमोवाकं प्रशास्महे, वन्दे मही च तां वाचम् अमृताम् आत्मनः कलामि। अनन्तरम् अन्वयविधानमपि जानन्तु। तत्र क्रियापदं कुत्र अस्ति इति अन्वेषणं कुर्वन्तु। अस्मिन् श्लोके वन्दे मही इति क्रियापदमस्ति, अतः तदनुसारं पदानि योजयन्तु। यथा पूर्वेभ्यः कविभ्यः इदं नमोवाकं प्रशास्महे, अस्मिन् अर्धांशे प्रशास्महे इति क्रियापदम् इति जानन्तु। पुनः आत्मनः कलां ताम् अमृताङ्गवाचं वन्दे मही च इति द्वितीयार्धे अपि
अन्यदेकं क्रियापदमस्ति अन्यं जानन्तु। अतः अत्र अस्मिन् मङ्गलपद्ये केचन शब्दाः सन्ति, तेषामपि शब्दानां नाम पदानाम् अस्माकम् अर्थज्ञानमपेक्षते। अत्र महाकविः भवभूतिः एकां सूचनां करोति यद् ततः पूर्वमपि इयं रामकथा संस्कृतकाव्ये संस्कृतकविसाम्राज्ये प्रसिद्धा अस्ति। अतः ये पुरातनकवयः वाल्मीकि कालिदास प्रमुखः ये प्राचीनः कवयः रामकथायाः विषये कथितवन्तः तेभ्यः सर्वेभ्यः पूर्वकविभ्यः वाल्मीकि कालिदासादिभ्यः पुरातनकाव्यकर्तृभ्यः सः मम वचनानि निवेदयति इच्छति। अतः पूर्वेभ्यः कविभ्यः इति पदं पुरातनकाव्यकर्तृभ्यः रामकथायाः कविभ्यः वाल्मीकिकालिदासादिभ्यः इत्यादि। इदम् इदं नाम प्रकृते ग्रन्थे अस्मिन् यद् मङ्गलाचरणरूपं भवन्तः सर्वे जानन्ति। यदा मङ्गलाचरणस्य सन्दर्भः आगमिष्यति वयं पश्यामः भारतीयकाव्यरचनापरम्परा भारतीयग्रन्थरचनापरम्परा भारतीयग्रन्थरचनापरम्परायां महाभाष्यकारः कथयति मङ्गलादीनि मङ्गलवध्यानि मङ्गलान्तानि च शास्त्राणि प्रसन्ते इत्यादि। अतः सर्वेपि ग्रन्थकारः स्वीय प्रायश्चितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं ग्रन्थादौ मङ्गलाचरणं कुर्वन्ति। अतः इदं मङ्गलाचरणरूपं नमो वाकं नमो वचनं प्रशास्महे निर्दिशामः। आत्मनः कृते अत्र बहुवचनप्रयोगं करोति कवि। आत्मनः नाम परमात्मनः कलाम् अंशभूतां तां प्रसिद्धाम् अनिर्वाच्यं वा अमृतां शाश्वतीं वाचं वाग्देवतां वन्दे महि वयं प्रणमामः इति भवभूतिः निवेदयति। तर्हि एतस्य मङ्गलपद्यस्य कः भावार्थः भवितुमर्हति? सरलेन संस्कृतेन यदि वयम् एतस्य मङ्गलपद्यस्य व्याख्यानं कर्तुं गच्छामः तर्हि इत्थं भवितुमर्हति। महाकविः भवभूतिः उत्तररामचरितमिति नाटकं कर्तुम् अभिलषति। अतः शिष्टाचारपरिपालनाय नाटकस्यास्य निर्विघ्नपरिसमाप्तये च ग्रन्थारम्भे मङ्गलमाचरति। भारतीयशास्त्रपरम्परायाम् आशीर्वादात्मकं नमस्कारात्मकं वस्तुनिर्देशात्मकं चेति त्रिविधं मङ्गलाचरणं विधीयते। अत्र नमस्कारात्मकं मङ्गलाचरणं कृतमस्ति। रामकथायाः कविभ्यः व्यास वाल्मीकि कालिदासादिभ्यः पुरातनकाव्यकर्तृभ्यः मङ्गलाचरणरूपं नमोवचनं विनिवेदयति महाकविः। किञ्च परमात्मनः अंशभूतां प्रसिद्धां वाग्देवतां प्रति प्रणमति। मङ्गलाचरणादिविषये अत्र भवभूतेः नाट्यकलादिविषये च अस्माभिः उत्तररामचरितपाठ्यक्रमस्य द्वितीयभागे सविस्तरं तत्र आलोचितमस्ति। भवन्तः तदानीं पठिष्यन्ति श्रोष्यन्ति। यदि अत्र अस्मिन् मङ्गलपद्ये तत्र कानिचित् पदानि सन्ति तेषां पदानां तर्हि व्याकरणशास्त्रदृष्ट्या चर्चां कुर्मः। कविभ्यः नमः, अत्र कविभ्यः का विभक्तिः अस्ति? चतुर्थीविभक्तिः अस्ति किल, नमः योगे चतुर्थी विभक्तिः अस्ति इति भवन्तः जानन्ति। नमः स्वस्ति स्वासदादि पाणिनिसूत्रम् इति भवन्तः शनैः शनैः एतस्य मङ्गलपद्यस्य अपि तत्र पदव्याख्यानं व्याकरणशास्त्रानुगुणं कर्तुं शक्नुवन्ति। एवं नमो वाकं नमः इति शब्दस्य वाकः वचनं यस्मिन् तत् इति भूब्रीसमासद्वारा नमो वाकम् इति पदं सिद्ध्यति। एवं तत्र नमो वाकम् इति क्रियाविशेषणं प्रशास्महे इति पदं कुतः आगतम्? आङ् उपसर्गपूर्वक इच्छातर्कसाधातोः स्थाने प्र उपसर्गपूर्वकसाधातोः प्रयोगः कृतः। आङ्पूर्वकत्वं शासे प्रहितमिति सिद्धान्तकौमुदीवचनमत्र अस्ति, अत्र न दोषः। अतः नमोवाकं प्रशास्म इति पदं सिद्धमस्ति। एवञ्च अस्मिन् मङ्गलपद्ये पथ्यावक्त्रं छन्दः लक्षणं विजोर्जेन सरिदुभरतु पथ्यावक्त्रं प्रतिनिधमिति तत्र छन्दशास्त्रानुसारम् अस्माभिः ज्ञातव्यं भवति। अस्मिन् मङ्गलपद्येपि श्लेषालङ्कारः अस्ति।
तल्लक्षणं च श्लिष्टैः पदैरनेकार्थविधाने श्लेषयिष्यते इत्यादि। अत्र कविनिष्ठ गुरुजनविषय भगवद्विषया च रतिः प्रधानतया अभिरुच्यते, अतः भगवद्गुणिकाविदम् मम प्रियच्छात्राः भवन्तः यदा काव्यतत्त्वस्य अध्ययनं करिष्यन्ति तदानीम् अवश्यं ज्ञास्यन्ति कुत्र रसध्वनिः कुत्र भवध्वनिश्च। तद्विषये वयं ध्वन्यालोककायप्रकाशादिग्रन्थानाम् अध्ययनसमये ज्ञातुं शक्नुमः। भवतां प्रीत्यर्थं मम मातृभाषया ओडियाभाषयादि कानिचित् पदानि वक्तुं शक्नोमि। भवन्तः आपणमाने जेतेबेळे काव्यशास्त्रीयग्रन्थ ध्वन्यालोकर अध्ययन करिवे कायप्रकाशर अध्ययन करिवे सेतेबेळे जाणिपारिवे जे व्यंग्यार्थ होचि तीन प्रकार, वस्तु व्यंग्य, अलंकार व्यंग्य, आउ रस व्यंग्य। आउ आनंदवर्धन जे ध्वनि लक्षण कले व्यंग्यार्थ प्रदान ध्वनि यत्रार्थ शब्दो वा तमर्थ भवसज्जनीकृत स्वार्थो यंत कवि विशेष स ध्वनिति सुरी कथित, से गोटे कथा स्पष्ट करि देले जे काव्य रे वस्तुरूपक व्यंग्य अर्थति प्रधान से वस्तु ध्वनि, जेउटी अलंकारक व्यंग्य अर्थ प्रधान से अलंकार ध्वनि, जेउटी रसादि रूप व्यंग्य अर्थ से रस ध्वनि। ए कथा से कहि देले आगक मध्ये आमको सूचाई देले जे बेळे बेळे रस रूपक व्यंग्य अर्थति प्रधान होइ न थाए सेति रसबद अलंकार हुए, सेतिपाई से कहि देले प्रधान अन्यत्र वाक्यार्थ यत्रांगंत्र साद। ए सब प्रसंगांतर कथा अछि, मु आपन मानको गोटिए कथा कहिबो कि मने गोटिए चाहुछि तले भावध्वनि कोटि होछि। एक कथा ममट मध्य कहीदे भाव प्रत्यक व्यभिचारी कथा अंजित जो काव्य रति नायक नायिका विषयिणी कामता विषय रति से श्रृंगार रस निर्दिष्ट अच्छे कामतादि विषय रति भिन्न जदि पुत्रादि विषयिणी गुरु विषयिणी देव विषयिणी कवि विषय रति ता भावध्वनि अटे। तेणुक लक्ष्य को ये आई उत्तरामचरित मंगल पद्यरे गुरुजन विषया भगवद विषया चरति प्रधानतया विद्यते, अतः इदम भवध्वनि काव्यम अस्ति, यह एक भवध्वनि काव्य बोली जानतु। आ मध्य गोटे कथा प्रमाण मन रखु जिते सब साहित्य अच्छी जिते सब स्तुति काव्य अच्छी सब गुड़िक देखिए भवध्वनि काव्य आम उत्तर रामचरित नाटक विषय पढ़ला बेले खंड आमे जो चारों प्रथम द्वितीय तृतीय चतुर्थ अंक आमे प्रथम अंक सार कथा जानिले एवं पांचटी श्लोक को पढ़वार कौशल आम शिखा। तो द्वितीय श्लोक कवि कौन यम ब्रह्मांड यम देवी बागवश्यवा वर्तते उत्तरम रामचरितम तत्प्रणीतम प्रयोक्षते। आमे पूर्व भली पदच्छेद करिबा जोड़ी जोड़ी संधि अच्छी फिटे दबा यम ब्रह्मानम यम देवी बागवस्या इव अनुवर्तते उत्तरम रामचरितम तत्प्रणीतम प्रयोक्षते। इति मध्य सेमिति क्रियापद को अनुकरण करी अन्वय करिबा यम ब्रह्मानम यम देवी बागवस्या इव अनुवर्तते प्रणीतम उत्तरम रामचरितम प्रयोक्षते। हमें इके भावार्थ को एठी माने पकेबा अयम महाकवि ही भवभूति ही साक्षात ब्रह्मास्त अतः भगवती सरस्वती ब्रह्मानं मत्वा यम भवभूतिं सर्वदा अनुसरति तेन प्रणीतम उत्तर रामचरितम नाम नाटक संपत्ति अस्माभिः अभिनेष्यते। अनेन सिद्ध सरस्वती कहलासौ भवभूतिः न तु साधारण कविः इति प्रतीयते। स्वयं कविः प्रसिद्धता विषयत्र अस्माकं कृते निवेदयति। अस्मिन् श्लोके भी अत्र उत्प्रेक्षालङ्कारः अयं कविः न साधारण कविः अभी तो ब्रह्मा इति संभावनायां अत्रापि सूत्रेक्षालङ्कारस्य सूचना प्राप्यते। भवन्तः सर्वे ग्रन्थान्तरे सूत्रेक्षालङ्कारस्य लक्षणानि पठिष्यन्ति संभावनमतुत्प्रेक्ष्या प्रकृतस्य परिणयति इत्यादि काय प्रकाश। उत्तररामचरितम् इति नाटकस्य नाम
लोकेशन सुनीतमस्ति तत्र नाटके किमुच्यते नामकार्यं नाटकस्य गभीरार्थप्रकाशः।